पतंजलि योगा सूत्र चैप्टर 1 समाधिपादः समाधिपादः सूत्र 3 तदा दृष्टुः स्वरूपे अवस्थानम् तदा दृष्टुः स्वरूपे अवस्थानम् तदा दृष्टुः स्वरूपे अवस्थानम् तदा दृष्टुः स्वरूपे अवस्थानम्. So in this sutra there are 4 words. Tada dृष्टुः स्वरूपे अवस्थानम्. तदा दृष्टुः स्वरूपे अवस्थानम्. Okay, so now let's chant together in a rhythm. ठीक है? Okay, we'll do half. तदा दृष्टुः तदा दृष्टुः स्वरूपे अवस्थानम् वेरी गुड. अब हम लोग क्या करेंगे, चैन पूरा करेंगे. कैसे? तदा दृष्टुः स्वरूपे अवस्थानम् सदा दृष्टुः स्वरूपे अवस्थानम् तदा दृष्टुः स्वरूपे अवस्थानम् तदा दृष्टुः स्वरूपे अवस्थानम्.